अथ चतुर्थकाण्डे पञ्चमप्रश्नप्रारम्भः रुद्रप्रश्नप्रारम्भः। नमस्ते रुद्रमन्यभूतोत इषवे नमः। नमस्ते स्त्रुधन्वने बाहुभ्यामुदते नमः। यात इषु शिवतमा शिवम् बभूवते धनुः। शिवाशरव्या यातवतया नो रुद्रमृडया। याते रुद्रशिवातनोरघोरापापकाशिनी। तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः। यामिषम् गिरिशन्तहस्ते बिभर्ष्यस्तवे। शिवाङ्गिरित्रताङ्गुरपाहिगोऽसेः पुरुषम् जगत्। श्रेणवचसा त्वा गिरिशाच्छा वदामसि। यथा नः सर्वमित्यगदयक्ष्मगो सुमनासत्। अध्यवाचदति भक्ता प्रथमो दैव्याभिषक्। अहेवश्च सर्वाङ्गम्भयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रारुण उत बभ्रस्व मङ्गलः। एते मागो रुद्रा अभितो दिक्षुश्रुताः सहस्रशो वैशामोहेण इमहे। असौ यो वसर्पदिनीलग्रीवो विलोहितः। उदैनम् गोपादृशन्नदृशन्नदहार्यः। उदैनम् विश्वा भूतानि च दृष्टा मृडयातिनः। नमोऽस्त्वनीलग्रीवाय सहस्राक्षाय मीढुषे। अथो ये यस्य सत्त्वानोऽहन्देभ्योऽकरम् नमः। प्रमञ्चसन्मनस्वभयोराज्ञयोर्ज्याम् नास्त देहस्थैषवत्पराता भगवोऽवप। अवदत्यधनस्त्वगो सहस्राक्षशतेषुते। श्रीजशल्यानाम् मुखा शिवो नः सुमना भव। विद्यन्दनकपर्दिनो विशल्यो बाणवागूत। अनेशन्नस्येषव आपुरस्य निषङ्गतिः। याते हेतृम्मेषष्टमहस्ते बभूवते धनुः। तयास्माद्विश्वदस्त्वमयक्ष्मया परिभुज। नमस्ते अस्त्वायुधायानादताय धृष्णवे। उभाभ्यामुदते नमो बाहुभ्यान्तपधन्वने। परिते धन्वनो हेतिरस्मान्मृणक्त विश्वतः। अथो यैषुजस्तवारे अस्मन्निधेहितम्। नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये। नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये। नमो नमः सस्पिञ्जराय त्विषीमते पथीनाम् पतये। नमो नमो बभ्रुषाय विव्याधिरेन्नानाम् पतये। नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतये। नमो नमो भवस्य हेत्यैजगताम् पतये। नमो नमो ृत्रायातता विनेक्षेत्राणाम् पतये। नमो नमः सूतायाहञ्च यवनानाम् पतये। नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये। नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये। नमो नमो भवन्तये हरिवस्कृतायौषधीनाम् पतये। नमो नम उच्चैर्घोषाय क्रन्दयते वत्तीनाम् पतये। नमो नमः कृत्स्नवीता यथावते सत्त्वनाम् पतये नमः। नमः सहमानाय निव्याधिनः व्याधिनीनाम् पतये। नमो नमः ककुभाय निषङ्गिणे स्तेनानाम् पतये। नमो नमो निषङ्गिन इषदिपदे तस्कराणाम् पतये। नमो नमो वञ्चते परिवञ्चते स्थायूनाम् पतये। नमो नमो निचेरवे परिचरायारण्यानाम् पतये। नमो नमः सृकादिभ्यादिघामुष्णताम् पतये। नमो नमो शिवद्योनक्रन्दरभ्यः प्रकृन्तानाम् पतये। नमो नम उष्णीषिणे गिरिचराय कुलञ्चानाम् पतये। नमो
नम इषमद्योदन्वाविभ्यश्च वो नमो नम आदन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमास्यद्भ्यो विध्यद्भ्यश्च वो नमो नम आसीनेभ्यश्रुजानेभ्यश्च वो नमो नम स्वभ्यो जाकृद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नम सभाभ्यस्तभापदिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपदिभ्यश्च वो नमः नम आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्कृणुहदेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपदिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो नमो गणेभ्यो गणपदिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपदिभ्यश्च वो नमो नमस्सेनाभ्यस्येनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहेतुभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नम इषकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नम मृगयुभ्यश्वरिभ्यश्च वो नमो नमश्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपत्तिने दिव्यप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेढष्टमाय च शुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते परिशीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशमे चाधिराय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सौख्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुषेणाय चाशुरथाय नमः शूरागजावभिन्दते च नमो वर्मिणे च वरोचिने च नमो भिल्मिने च कवचिने नमः श्रुताय च श्रुतसेनाय च नमो दन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गणे चेषु धिमते च नमस्तीक्ष्णे च वेचायुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वत्स्याय च नमः काट्याय च नीप्याय च नमः सोऽप्याय च सरस्याय च नमो नात्याय च वैषन्ताय च नमः कोप्याय च वट्याय च नमो वृष्याय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नम ईद्रियाय दादत्याय च नमो वाच्याय च रेष्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शृङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्ते च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कौल्याय च नमः पार्याय च नमः प्रदरणाय चोत्तरणाय च नमनाताल्याय चालाद्याय च नमः शष्प्याय धेन्याय च नमस्य गत्याय च प्रभात्याय च नम हिरण्याय च प्रवध्याय च नमः कृगोशिलाय च क्षयनाय च नमः कवर्जने च पुनस्तये च नमः गोष्ठ्याय च गृह्याय च नमः स्तन्याय च गेह्याय च नमः काट्याय च गह्मरेष्ठाय च नमो हृदय्याय च वेष्ट्याय च नमः पागोसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्म्याय च सूर्म्याय च नमः पुण्याय
यजपन्नशज्ञाय च नमोपगुरुमाणाय चाभिघ्नते च नमाख्यगते च प्रक्षिदते च नमो वक्रिकेभ्यो देवानागम् हृदयेभ्यो नमो वृक्षीणके नमो विजन्मत्येभ्यो नम आनिर्हतेभ्यो नम आमीमत्येभ्यः द्रापे अन्धदस्पदे दरिद्रन्नीलोहिता येषाम् पुरुषाणामेषाम् पशूनाम् मामेन्मा रोमो येषाम् किञ्चनाममत याते रुद्रशिवा तनोश्शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे हिमागो रुद्राय तमसेकवर्तिने क्षेत्रेराय प्रभरामहे मतिम् यथानश्यमसत्यपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातरम् पुराणारुद्रोतनोमयस्पृथि क्षेत्रीराय नमसा विधेमते यच्छञ्जयोश्च मनुरायजे पिता तदश्यामतवरुद्रप्रणीतौ मानवमहान्तमुतमानोऽर्थकम् मानवक्षन्तमुतमानवक्षितम् मानवमते पितरम् मोदमातरम् प्रियामानस्तनवो रुद्रीरिषः मानस्तोकेतन ये मान आयुषिमानो गोषुमानो अश्वेषरीरिषः वीरान्मानो रुद्रभामिदावधेरविष्मन्तो नमसा विधेमते आरात्ते गोक्षपुरुषज्ञे क्षेत्रीराय सुन्नमस्मेदे अस्तु कक्षा च नोऽजितदेव ब्रूह्यथा च नः शर्म यच्छत्रिपुरुहाः सुविश्वदङ्गर्थसदयुवानम् मृगन्न भीममुपहत्वमग्रम् पुराजरित्रे रुद्रस्तवा नो अन्यन्ते अस्मन्निव बन्धुसेनाः कर्णो रुद्रस्य हेतुर्पुरुणक्तपरिद्वेषस्य धर्मदिनकायोः अवस्थिरामखवर्ध्यस्तनुष्वमेद्धस्तोकायतनयाय मृडय मेष्टमशिवतमशिवो न सुमना भव परमे वृक्ष आयुधम् निधाय कृत्तिम् वसानाचरपिनाकम् बिभ्रदागहि त्रिगिरिदविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगो हेतयोऽन्यमस्मन्निव बन्धुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः पाशामीशानो भगवः प्राचीना मुखाकृधि सहस्राणि सहस्रशो ये रत्नाधिकोम्याः तेषागो सहस्रयो जने वधन्वानि जन्मसि अस्मिन्महत्यर्नवेऽन्तरिक्षे भवाधि नीलग्रीवाश्चिदिगण्ठाः शर्वाधाक्षमाधराः नीलग्रीवाश्चिदिगण्ठादिवगो रुद्रा उपश्रुताः ये वृक्षेषु सत्पञ्जरा नीलग्रीवाभिलोहिताः ये भवतानामधिपदयो विशिखासः कवर्तिनः ये अन्येषु विभिद्यन्ति पात्रेषु पिबतो जनान् ये भवाम्पथिरक्षयैरवृता युव्युधः ये तीर्थानि प्रचरन्ति सृकावन्तोऽभिषङ्गिनः य एतावन्तश्च भूयागोसश्च दिशोर्द्राविदस्थिरे तेषागोसहस्रयो जने वधन्वानि तन्मसि तमोर्द्रेभ्यो ये पृथिव्यायेन्द्रिक्षे ये दिव्येषामुन्नम् मातो वरुषमिषवस्तेभ्यो दशप्राचेर्दश दक्षिणादश प्रदेशेर्दशोदीचेर्दशोऽर्थास्तेभ्यो नमस्ते नृडयम् कृतेयम् युष्मायश्च नात्वेष्टितम् भोजम् भेदधामि इति चतुर्थकाण्डे पञ्चमः प्रश्नः समाप्तः